नारायणं परं ब्रह्मा सर्वकारणकारकं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशशिरोवतु प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः आकाशराट्सुतानाथ आत्मानौ मे सदावतु देवदेवोत्तमं पायद्देहौ मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्नामकं कर्म साफल्यं नः प्रयच्छतु य एतद्वज्रकवचमभेद्यं वेङ्कटेशितुः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः श्री वेंकटेश्वर कवच स्तोत्रम संपूर्णं। भोगी भोगः शयनीय शायिनी स्वामिन् लक्ष्मीश भगवन्